CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। दशमः पाठः सन्निमिते वरं त्यागः। कोष्ठके क भागः। पृष्ठसंख्या 11,100। पृष्ठस्य दक्षिणतः एकं स्कैनर् अस्ति। एतस्य पाठस्य अधिकाधिकं ज्ञानाय स्कैन् कर्तुं शक्नुवन्ति। संस्कृतवाङ्मये कथासाहित्यस्य विशिष्टं स्थानमस्ति। कथानां द्वारा अतीव मनोरञ्जकतया जीवनसम्बन्धाः विविधाः उपदेशाः प्रेरणाः हि एतस्य साहित्यस्य प्रयोजनम्। संस्कृतस्य कथासाहित्यस्य अत्यन्तं समृद्धं वैविध्यपूर्णं च अस्ति। प्रस्तुतः पाठः हितोपदेशः इत्यस्मात् ग्रन्थात् स्वीकृतः। राज्ञः शूद्रकस्य सेवायां नियुक्तस्य कस्यचित् वीरवरनामकस्य कर्तव्यनिष्ठस्य राजपुत्रस्य वैशिष्ट्यस्य वर्णनं कथायाम् अत्र वर्तते। सः राज्ञः राष्ट्रस्य च रक्षणाय स्वप्राणान् अपि अर्पयितुम् उद्यतः अभवत्। तस्य स्वामिभक्तिः राष्ट्राय समर्पणभावः च प्रेरणार्हः। अत्र एषः पाठः भागद्वये अस्ति। पठनीया इयं वीरवरकथा, अनुकरणीयः अयं वीरवरः। आसीत् शोभावती नाम काचित् नगरी। तत्र शूद्रको नाम महापराक्रमी नानाशास्त्रवित् पूतचरित्रः महिपतिः प्रतिवसति स्म। अथैकदा वीरवरनामा राजपुत्रः वृत्त्यर्थं कस्मादपि देशात् राजद्वारम् उपागच्छत्। तेन सह वेदरता नाम तस्या पत्नी, शक्तिधरो नाम सुतः, वीरवती नाम कन्या च समायाताः। चित्रे द्रष्टुं शक्नुवन्ति राजसभायां राजा स्वचत्वारमन्त्रिणा सह उपविष्टः अस्ति। सम्मुखे वीरवरः स्वहस्ते खड्गं नीत्वा स्थितः अस्ति। पृष्ठसंख्या 12,100। अत्र चर्चा जायमाना अस्ति। वीरवरः प्रतिहारं वीक्ष, भो प्रतिहार, वृत्त्यर्थम् आगतो राजपुत्रोऽस्मि, तस्मान्नय मां स्वामिनः समीपम्। कोष्ठके ततो दौवारिकः तं प्रभोः समीपम् अनयत्। वीरवरः प्रणाम पुरस्सरं सविनयम्। देव, यदि सौभाग्येन अहं भवतः सेवायां नियोजितः, तर्हि यदा दिश्यते तत् श्रद्धया पालयिष्यामि। राजा, किं ते वर्तनम्? वीरवरः प्रतिदिनं सुवर्णशतचतुष्टयं देव। राजा, का ते सामग्री? वीरवरः इमौ बाहु, एष खड्गश्च। राजा, नैतच्छक्यम्। कोष्ठके तत् श्रुत्वा वीरवरः राजानं प्रणम्य राजसभातः निर्गतः। मन्त्री तदालोक्य, देव, दिनचतुष्टयस्य वेतनार्पणेन प्रथमं परीक्षताम् स्वरूपमस्य वेतनार्थिनो राजपुत्रस्य। किमुपपन्नम् एतत् वेतनं न वेति? अथ मन्त्रिणा वचनात् ताम्बूलदानेन नियोजितो असौ राजपुत्रो वीरवरो नरपतिना। स च राजपुत्रः प्रतिदिनं प्रभाते राजदर्शनादनन्तरं स्ववेतनस्य यच्छति देवेभ्यः अर्धम्। स्थितस्य चार्धं दरिद्रेभ्यो ददाति, निक्षिपति च तदवशिष्टं भोज्यविशालव्ययार्थं पत्न्याः हस्ते। ततो युद्धायुतः सः राजद्वारम् अहर्निशं सेवते। यदा राजा
स्वयम् आदिशति तदा याति स्वगृहम्। अथैकदा कृष्णचतुर्दश्याम् अर्धरात्रे स राजा श्रुतवान् करुणरोदनध्वनिं कश्चन। अत्र चित्रे राजा मन्त्रिणा सह चर्च्यमानः अस्ति। पृष्ठसङ्ख्या 13+100। पुनः राजा कोऽत्र द्वारि तिष्ठति? वीरवरः सेवको वीरवरो अत्र द्वारि वर्तते देव। राजा क्रन्दनम् अनुसर राजपुत्र। वीरवरः यथादिशति देवः। कोष्ठके ततो असौ तद्रोदनस्वरम् अनुसरन् प्रचलितः। राजा कोष्ठके स्वगतम् नैष गन्तुम् अर्हति राजपुत्र एकाकी सूचिभेद्ये तिमिरेऽस्मिन्। तस्मात् अहमपि गच्छामि पृष्ठतो अस्य निरूपयामि च किमेतदिति। ततो नरपतिः खड्गपाणिः तस्य अनुसरणक्रमेण बहिः निरगच्छत् नगरीद्वारात्। अथ गच्छता राजपुत्रेण बहिः नगरादालोकिता रोदनपरा कापि सुन्दरी दिव्याभरणभूषिता। वीरवरः का त्वमम्ब किमर्थं विलपसि? चित्रे अरण्यप्रदेशे वीरवरनामकः पुरुषः मात्रा सह चर्च्यमानः अस्ति। तथा च वृक्षस्य पृष्ठे राजा पश्यन्नस्ति सर्वम्। पृष्ठसङ्ख्या 14+100। राजलक्ष्मीः वत्स अहम् एतस्य भूपालस्य शूद्रकस्य राजलक्ष्मीः अस्मि। चिरमेतस्य भुजच्छायायां सुमहता सुखेन निवसामि। साम्प्रतं तु देव्या अपराधेनाद्य प्रवृत्ति तृतीये दिवसे राजा पञ्चत्वं यास्यति। तदाहम् अनाथा भविष्यामि। तदिदानीं नात्र स्थास्यामीति क्रन्दामि। वीरवरः कोष्ठके तदाकर्ण्य प्रणिपत्य भगवति अस्त्यत्र कश्चिद् उपायो येन भगवत्याः पुनरिह चिरवासो भवति सुचिरं जीवति च स्वामी। राजलक्ष्मीः अस्ति वत्स एकैवात्र प्रवृत्तिः सा चातीव दुस्साध्या। वीरवरः साष्टाङ्गं नमस्कृत्य अम्ब कथय कः सः उपायः दुस्साध्यः? राजलक्ष्मीः श्रूयतां पुत्र यदि त्वया स्वस्य सर्वतः प्रियं वस्तु सहासवदनेन भगवत्यै सर्वमङ्गलायै उपाहारः क्रियते तदा पुनर्जीविष्यति। राजा शूद्रको वर्षाणां शतम् अहं च सुखेन निवत्स्यामि। कोष्ठके ततः सा तत्क्षणादेव गता अदृश्यतां तत्सम्मुखात्। वयं शब्दार्थान् जानीमः। अत्र पञ्चकोष्ठाः सन्ति। प्रथमे कोष्ठे शब्दः, द्वितीये अर्थः, तृतीये हिन्दी, चतुर्थे इंग्लिश, पञ्चमे च मातृभाषया अर्थं लिखत इति अस्ति। शब्दः महीपतिः, अर्थः भूपालः, हिन्दी राजा, इंग्लिश किंग, मातृभाषायां लिखन्तु। शब्दः महापराक्रमी, अर्थः अति बलशाली, हिंदी बहुत बलवान, इंग्लिश वेरी ब्रेव, स्वमातृभाषायां लिखन्तु। शब्दः नाना शास्त्रवित्, अनेकेषां शास्त्राणां ज्ञाता, अर्थः हिंदी अनेक शास्त्रों का ज्ञाता, इंग्लिश हु नोज मैनी शास्त्रास, स्वमातृभाषायां लिखन्तु। शब्दः पूतचरित्रः, अर्थः पवित्रं चरित्रं यस्य, हिंदी
पवित्र चरित्र वाला। इंग्लिश ऑफ हाई कैरेक्टर। स्वमातृभाषायां लिखन्तु। शब्दः प्रतिवसति स्म, अर्थः अवसत्। हिन्द्यां रहता था। इंग्लिश लिव्ड। स्वमातृभाषायां लिखन्तु। शब्दः वृत्त्यर्थम्, अर्थः आजीविकां प्राप्तुं। हिंदी आजीविका पाने के लिए। इंग्लिश टू गेट लाइवलीहुड। स्वमातृभाषायां लिखन्तु। शब्दः समायाताः, अर्थः आगतवन्तः। हिंदी आए। इंग्लिश केम। स्वमातृभाषायां लिखन्तु। शब्दः प्रतिहारम्, अर्थः द्वारपालम्। हिंदी द्वारपाल को। इंग्लिश टू द डोर कीपर। स्वमातृभाषायां लिखन्तु। पृष्ठसंख्या 15,100। अत्रापि पञ्चकोष्ठाः सन्ति। प्रथमे कोष्ठे शब्दः, द्वितीये कोष्ठे अर्थः, तृतीये हिंदी, चतुर्थे इंग्लिश, पंचमे मातृभाषायाम् अर्थं लिखत। शब्दः दौवारिकः, अर्थः द्वारपालकः। हिंदी द्वारपाल। इंग्लिश गेटकीपर। स्वमातृभाषायां लिखन्तु। शब्दः वर्तनम्, अर्थः वेतनम्। हिंदी वेतन। इंग्लिश सैलरी। स्वमातृभाषायां लिखन्तु। शब्दः उपपन्नम्, अर्थः उपयुक्तम्। हिंदी उपयुक्त। इंग्लिश अप्रोप्राइट। स्वमातृभाषायां लिखन्तु। शब्दः सुवर्णशतचतुष्टयम्, अर्थः चतुश्शतसंख्यकाः स्वर्णमुद्राः। हिंदी 400 स्वर्णमुद्राएं। इंग्लिश 400 गोल्ड कॉइन्स। स्वमातृभाषायां लिखन्तु। शब्दः निर्गतः, अर्थः बहिः गतवान्। हिंदी बाहर चला गया। इंग्लिश वेंट आउट। स्वमातृभाषायां लिखन्तु। आलोक्य शब्दः, अर्थः दृष्ट्वा। हिंदी देखकर। इंग्लिश आफ्टर सीइंग। स्वमातृभाषायां लिखन्तु। शब्दः नियोजितः, अर्थः सेवायां नियुक्तिः। हिंदी नियुक्त। इंग्लिश अपॉइंटेड। स्वमातृभाषायां लिखन्तु। शब्दः उपपन्नम्, अर्थः युक्तियुक्तम्। हिंदी उचित। इंग्लिश सुटेबल। स्वमातृभाषायां लिखन्तु। शब्दः धृतायुधः, अर्थः शस्त्रयुक्तः। हिंदी शस्त्र धारण किए हुए। इंग्लिश आर्म्ड। स्वमातृभाषायां लिखन्तु। शब्दः अहर्निशम्, अर्थः दिवसः रात्रिः च। हिंदी दिन रात। इंग्लिश डे एंड नाइट। स्वमातृभाषायां लिखन्तु। शब्दः करुणरोदनध्वनिम्, अर्थः करुणाजनकं रोदनध्वनिम्। हिंदी करुणाजनक क्रंदन ध्वनि। इंग्लिश स्वेरफुल वॉइस। स्वमातृभाषायां लिखन्तु। शब्दः व्यचिन्तयत्, अर्थः अचिन्तयत्। हिंदी सोचा। इंग्लिश थॉट। स्वमातृभाषायां लिखन्तु। शब्दः सूचिवेद्ये, अर्थः गहने। हिंदी सघन। इंग्लिश डेंस। स्वमातृभाषायां लिखन्तु। शब्दः तिमिरे, अर्थः अंधकारे। हिंदी अंधकार में। इंग्लिश इन डार्कनेस। स्वमातृभाषायां लिखन्तु।
शब्दः पृष्ठतः, अर्थः पृष्ठभागात्, हिंदी पीछे से, इंग्लिश फ्रॉम बैक। स्वमातृभाषायां लिखन्तु। शब्दः निरूपयामि, अर्थः पश्यामि, हिंदी देखता हूँ, इंग्लिश आई सी। स्वमातृभाषायां लिखन्तु। शब्दः खड्गपाणिः, अर्थः खड्गवान् जनः, हिंदी खड्गधारी, इंग्लिश वन विथ स्वॉर्ड। स्वमातृभाषायां लिखन्तु। शब्दः रोदनपरा, अर्थः रोदनं कुर्वती, हिंदी रोती हुई, इंग्लिश वीपिंग लेडी। स्वमातृभाषायां लिखन्तु। शब्दः विलपसि, अर्थः रोदनं करोषि, हिंदी रो रही हो, इंग्लिश कोष्ठके यू क्राइंग। स्वमातृभाषायां लिखन्तु। शब्दः क्रन्दामि, अर्थः रोदनं करोमि, हिंदी रो रही हूँ, इंग्लिश क्राइंग। स्वमातृभाषायां लिखन्तु। शब्दः साष्टांगं नमस्कृत्य, अर्थः अष्टभिः अंगैः सह प्रणामं कृत्वा, हिंदी आठों अंगों सहित प्रणाम करके, इंग्लिश विथ 8 पार्ट्स आफ्टर बोइंग। स्वमातृभाषायां लिखन्तु। शब्दः प्रत्युवाचः, अर्थः उत्तरं दत्तवती, हिंदी उत्तर दिया, इंग्लिश एंसर्ड। स्वमातृभाषायां लिखन्तु। पृष्ठ संख्या 16+100। अत्रापि पञ्चकोष्ठाः सन्ति। प्रथमे कोष्ठे शब्दः, द्वितीये अर्थः, तृतीये हिंदी, चतुर्थे इंग्लिश, पंचमे च मातृभाषायाम् अर्थं लिखत। शब्दः पंचत्वम्, अर्थः मृत्युम्, हिंदी मृत्यु को, इंग्लिश टू द डेथ। स्वमातृभाषायां लिखन्तु। शब्दः अनाथा, अर्थः स्वामिनं विना, हिंदी स्वामी के बिना, इंग्लिश विथआउट प्रोटेक्टर। स्वमातृभाषायां लिखन्तु। शब्दः प्रवृत्तिः, अर्थः आचरणं, हिंदी आचरण, इंग्लिश फॉलो अप। स्वमातृभाषायां लिखन्तु। शब्दः सुचिरम्, अर्थः दीर्घकालं यावत्, हिंदी दीर्घकाल तक, इंग्लिश फॉर लॉन्ग टाइम। स्वमातृभाषायां लिखन्तु। शब्दः दुस्साध्य, अर्थः काठिन्येन अनुपालनीया, हिंदी कठिनाई से पालन करने योग्य, इंग्लिश डिफिकल्ट टू बी फॉलोड। स्वमातृभाषायां लिखन्तु। शब्दः सहासवदनेन, अर्थः हास्ययुक्त मुखेन, हिंदी हास्ययुक्त मुख से, इंग्लिश विथ ए स्माइलिंग फेस। स्वमातृभाषायां लिखन्तु। शब्दः निवत्स्यामि, अर्थः वासं करिष्यामि, हिंदी रहूंगी, इंग्लिश वेल स्टे। स्वमातृभाषायां लिखन्तु। शब्दः तत्क्षणादेव, अर्थः तत्कालम्, हिंदी उसी क्षण, इंग्लिश ऑन द स्पॉट। स्वमातृभाषायां लिखन्तु। इदमत्र अवधेयम्। प्रथमः वाक्यान्वयः। संस्कृतभाषायाः अनेक वैशिष्ट्येषु अन्यतमः अस्ति मुक्तः पदविन्यासक्रमः। तन्नाम वाक्ये
कर्तृकर्मक्रियादिपदानि वयं स्वेच्छया भिन्नभिन्नक्रमेण नियोजयितुं शक्नुमः। तद्यथा रामः वनम् अगच्छत्, अगच्छत् रामः वनं, वनम् अगच्छत् रामः। एवं रूपेण अत्र पश्यन्तु, चित्रे भगवान् राम वनगमनक्रियायाम् अस्ति। पृष्ठसङ्ख्या 17,100। साहित्यम् एवं विविधपदविन्यासेन रमणीयं भवति। अस्मिन् पाठे एवं विधः मुक्तपदविन्यासः पुनः पुनः दृश्यते। अस्य अवलोकनेन संस्कृतवाक्यरचनायाः सौन्दर्यम् अवगच्छामः। पाठात् कानिचन उदाहरणानि पश्यन्तु। सामान्यवाक्यक्रमः। शोभावती नाम काचन नगरी आसीत्। कोष्ठके पाठे साहित्ये वाक्यक्रमः। आसीत् शोभावती नाम काचन नगरी। सामान्यवाक्यक्रमः। तद्विशिष्टं भोज्यविलासव्ययार्थं पत्न्याः हस्ते निक्षिपति च। कोष्ठके पाठे साहित्ये वाक्यक्रमः। निक्षिपति च तद्विशिष्टं भोज्यविलासव्ययार्थं पत्न्याः हस्ते। पाठकः पदानां विभक्तिं सम्यक् आलोच्य तेषाम् अन्वयं कुर्यात्। द्वितीयः भूतकालः। कालस्य प्रायः वर्तमानकालः, भूतकालः, भविष्यत्कालः इति त्रयः भेदाः सन्ति। एतेषु भूतकालः इति अतीतस्य कालस्य वाचकं पदमस्ति। सामान्यतः भूतकालाय लङ्लकारस्य प्रयोगः भवति। यथा अस्मिन् पाठे उपागच्छत्, उप् प्लस् अगच्छत्। कोष्ठके अनयत्, व्यचिन्तयत्, वियोगम् अचिन्तयत् इत्यादयः। एतत् अतिरिक्तं लट्लकारस्य क्रियापदेन सह स्म इत्यस्य योजनं कृत्वा अपि भूतकालस्य भावः प्रकट्यते। यथा अस्मिन् पाठे प्रतिवसति स्म। एवमेव भूतकाले धातुना सह क्तवतु प्रत्ययः अपि योज्यते। यथा अस्मिन् पाठे श्रुतवान् इति प्रयोगः। एतासु परिस्थितेषु वाक्यस्य संरचना कर्तृवाच्ये भवति। एवमेव भूतकाले क्तप्रत्ययस्य अपि योजनं भवति। यथा अस्मिन् पाठे निर्गतः, नियोजितः, आलोकिता इत्यादयः प्रयोगाः। तप्रत्ययस्य प्रयोगस्य सन्दर्भे वाक्यस्य संरचना कर्तृवाच्ये, कर्मवाच्ये, भाववाच्ये च भवति। कर्तृकर्मभाववाच्यानां विषये अग्रिमपाठस्य अवधेयांसे द्रष्टव्यम्। पृष्ठसङ्ख्या 18,100। अभ्यासात् जायते सिद्धिः। प्रथमः प्रश्नः। पाठम् आधृत्य उदाहरणानुगुणं लिखत आम् अथवा न। यथा किं राज्ञः शूद्रकस्य नगर्याः नाम शोभावती आसीत्। रिक्तस्थाने अस्ति आम् आसीत्। किं वीरवरः अनेकशास्त्राणां ज्ञाता आसीत्। रिक्तस्थाने अस्ति न। अग्रे एवमेव पूरयामः। क किं वीरवरः राजपुत्रः आसीत्। रिक्तस्थानं पूरयत। ख किं ते वर्तनम् इति किं शूद्रकः अपृच्छत्। रिक्तस्थानं पूरयत। ग किं वीरवरं राज्ञः समीपे दौवारिकः अनयत्। रिक्तस्थानं पूरयत। घ किं राजा शूद्रकः राजपुत्रं वीरवरं साक्षात् दृष्ट्वा एव वृत्तिम् अयच्छत्। रिक्तस्थानं पूरयत। ङ किं वीरवरः स्ववेतनस्य चतुर्थं
भागम् एव पत्न्यैः यच्छति स्म। रिक्तस्थानं पूरयत। च किं करुणरोदनध्वनिं राजा श्रुतवान्? रिक्तस्थानं पूरयत। छ किं करुणरोदनध्वनिः दिवसे श्रुतः आसीत्? रिक्तस्थानं पूरयत। ज किं राजलक्ष्म्या उक्तः उपायः अतीव दुस्साध्यः आसीत्? रिक्तस्थानं पूरयत। झ किं भगवती सर्वमङ्गला उपायं संसूच्य शीघ्रमेव अदृश्या अभवत्? रिक्तस्थानं पूरयत। द्वितीयः प्रश्नः। अधोलिखितान् प्रश्नान् पूर्णवाक्येन उत्तरत। क शूद्रकः कीदृशः राजा आसीत्? रिक्तस्थानं पूरयत। ख वीरवरः कस्य समीपं गन्तुम् इच्छति स्म? रिक्तस्थानं पूरयत। ग राज्ञः शूद्रकस्य का ते सामग्री इति प्रश्नस्य उत्तरं वीरवरः किम् अयच्छत्? रिक्तस्थानं पूरयत। घ वीरवरः स्वगृहं कदा गच्छति स्म? रिक्तस्थानं पूरयत। ङ वीरवरः स्ववेतनस्य अर्धं केभ्यः यच्छति स्म? रिक्तस्थानं पूरयत। पृष्ठसंख्या 49+100। च राजलक्ष्मीः कुत्र सुखेन अवसत्? रिक्तस्थानं पूरयत। छ राजलक्ष्म्याः दुःखस्य कारणं श्रुत्वा बद्धाञ्जलिः वीरवरः किम् अवदत्? रिक्तस्थानं पूरयत। तृतीयः प्रश्नः। उदाहरणानुसारं निम्नलिखितानि वाक्यानि अन्वयरूपेण लिखत। यथा वृत्त्यर्थम् आगतो राजपुत्रो अस्मि, तस्मान्नय मां स्वामिनः समीपम्। कोष्ठके अहं राजपुत्रः वृत्त्यर्थम् आगतः अस्मि, तस्मात् मां स्वामिनः समीपं नय। क आसीत् शोभावती नाम काचन नगरी। रिक्तस्थानं पूरयत। ख प्रतिदिनं सुवर्णशतचतुष्टयं देव। रिक्तस्थानं पूरयत। ग देव दिनचतुष्टयस्य वेतनार्पणेन प्रथमम् अवगम्यतां स्वरूपम् अस्य वेतनार्थिनो राजपुत्रस्य किमुपपन्नमेतत् वेतनं न वेति? रिक्तस्थानं पूरयत। घ क्रन्दनम् अनुसर राजपुत्र। रिक्तस्थानं पूरयत। ग अथ मन्त्रिणां वचनात् ताम्बूलदानेन नियोजितो असौ राजपुत्रो वीरवरो नरपतिना। रिक्तस्थानं पूरयत। च नैष गन्तुम् अर्हति राजपुत्र एकाकी सूचिभेद्ये तिमिरे अस्मिन्। रिक्तस्थानं पूरयत। छ भगवति अस्त्यत्र कश्चिद् उपायो येन भगवत्याः पुनरिह चिरवासो भवति, सुचिरं जीवति च स्वामी। रिक्तस्थानं पूरयत। ज तदा पुनर्जीविष्यति राजा शूद्रको वर्षाणां शतं। रिक्तस्थानं पूरयत। पृष्ठसंख्या 20+100। चतुर्थः प्रश्नः। उदाहरणानुगुणं पाठगतानि पदानि अधिकृत्य रिक्तस्थानानि पूरयत। यथा अथैकदा, अथ योगम् एकदा। तथैव वृत्त्यर्थं वृत्ति योगं रिक्तस्थानं। कस्मादपि रिक्तस्थानं योगम् अपि। कोऽपि कः योगं रिक्तस्थानं। राजपुत्रोऽस्मि रिक्तस्थानं योगम् अस्मि।
यथेष्टं, यथा योगं रिक्तस्थानं, वेतनार्पणेन, वेतनयोगं रिक्तस्थानं, तदालोक्य, रिक्तस्थानं योगम् आलोक्य, ततोऽसौ, ततः योगं रिक्तस्थानं, वर्तनार्थिनो, रिक्तस्थानं योगम् अर्थिनः, तदवशिष्टं, रिक्तस्थानं योगम् अवशिष्टं, राजदर्शनादनन्तरं, राजदर्शनात् योगं रिक्तस्थानं, वेति, रिक्तस्थानं योगम् इति। राजलक्ष्मीरुवाचः, राजलक्ष्मीः योगं रिक्तस्थानं, चार्धं, रिक्तस्थानं योगम् अर्धं, बहिर्नगरादालोकिता, बहिः योगं रिक्तस्थानं योगम् आलोकिता, कापि, रिक्तस्थानं योगम् अपि, प्रत्युवाच, प्रति योगं रिक्तस्थानं, राजलक्ष्मीरस्मि, रिक्तस्थानं योगम् अस्मि, स्थास्यामीति, स्थास्यामि योगं रिक्तस्थानं, भुजच्छायायां, रिक्तस्थानं योगं छायायाम्, अस्त्यत्र, अस्ति योगं रिक्तस्थानं, कश्चिदुपायो, रिक्तस्थानं योगम् उपायः। अत्र पुटस्य पृष्ठे 4 छात्राः सन्ति। वामभागे 2 बालिके, दक्षिणभागे 2 बालकौ स्तः। पृष्ठसंख्या 21+100। पञ्चमः प्रश्नः। अधोलिखितेषु वाक्येषु रक्तवर्णीयपदानि केभ्यः प्रयुक्तानि इति उदाहरणानुगुणं लिखत। यथा अहं भवतः सेवायां नियोजिते, रक्तवर्णे अस्ति भवतः, रिक्तस्थाने अस्ति राज्ञे। एवं रूपेण क ततः असौ तद्रोदनस्वरानुसरणक्रमेण प्रचलितः। रक्तवर्णे अस्ति असौ, रिक्तस्थानं पूरयतु। ख तत् अहम् अपि गच्छामि पृष्ठतोऽस्य, रक्तवर्णे अस्ति अहं, रिक्तस्थानं पूरयतु। ग चिरम् एतस्य भुजच्छायायां सुमहता सुखेन निवसामि, अत्र रक्तवर्णे अस्ति एतस्य, रिक्तस्थानं पूरयतु। घ सा चातीव दुस्साध्या, अत्र रक्तवर्णे अस्ति सा, रिक्तस्थानं पूरयतु। ङ किं ते वर्तनं, रक्तवर्णे अस्ति ते, रिक्तस्थानं पूरयतु। षष्ठः प्रश्नः। अधोलिखितानि वाक्यानि पठित्वा तेन सम्बद्धं श्लोकं पाठात् चित्वा लिखत। क राजलक्ष्मीः वदति यत् यदि वीरवरः स्वस्य सर्वप्रियं वस्तु त्यजति तदा सा पुनः शूद्रकस्य समीपे स्थास्यति। ख राजा शूद्रकः प्रथमं वीरवरस्य वृत्यर्थं प्रार्थनां न स्वीकरोति। ग एकदा कोऽपि वीरवरस्य नाम राजपुत्रः वृत्तिं प्राप्तुं राज्ञः शूद्रकस्य समीपं गच्छति। घ सः तस्य कर्तव्यनिष्ठां साक्षात् पश्यति। ग राजा मन्त्रिणां मन्त्रणया वीरवराय वृत्तिं यच्छति। रिक्तस्थानानि पूरयन्तु। अत्र दक्षिणभागे एकं चित्रमस्ति। तत्र वीरवरः नामकः पुरुषः राजलक्ष्म्या सह वार्तालापं कुर्वन् अस्ति। पृष्ठसंख्या 22+100। सप्तमः प्रश्नः।
अधोलिखितानां वाक्यानां पदच्छेदं कुरुत। यथा अथैकदा वीरवरनाम राजपुत्रः वृत्त्यर्थं कस्मादपि देशात् राजद्वारम् उपागच्छत्। अथ एकदा वीरवरनाम राजपुत्रः वृत्त्यर्थं कस्मादपि देशात् राजद्वारम् उपागच्छत्। क वृत्त्यर्थम् आगतो राजपुत्रो अस्मि, रिक्तस्थानं पूरयन्तु। ख अथैकदा कृष्णचतुर्दश्याम् अर्धरात्रे स राजा श्रुतवान् करुणरोदनध्वनिं कश्चन। ग तदहमपि गच्छामि पृष्ठतो अस्य निरूपयामि च किमेतदिति। घ अस्त्यत्र कश्चिदुपायो येन भगवत्याः पुनरिह चिरवासो भवति। ग एकैवात्र प्रवृत्तिः सा चातीव दुस्साध्या। योग्यताविस्तरः। प्रथमः पाठस्य भावानुगुणम् अत्र केचन श्लोकाः प्रदत्ताः सन्ति, एतान् पठत। कुर्वन्नेवेह कर्माणि जिजीवेषेच्छतं समाः एवं त्वयि नान्यथेतो अस्ति न कर्म लिप्यते नरः। एषः श्लोक यजुर्वेदे अस्ति। यथा छाया तपो नित्यं सुसंबद्धौ परस्परम् एवं कर्म च कर्ता च संश्लिष्टा वितरेतरम्। एषः श्लोकः पंचतन्त्रे अस्ति। कार्ये कर्मणि निवृत्ते यो वहुन्यपि साधयेत् पूर्वकार्यविरोधेन स कार्यं कर्तुमर्हति। एषः श्लोकः वाल्मीकिरामायणे अस्ति। अत्र दक्षिणभागे पश्यन्तु, महर्षि वाल्मीकिः आदिकविः च सः रामायणं लिखन् अस्ति। पृष्ठसंख्या 23+100। द्वितीयः पठत बोधत। जीमूतवाहनस्य कथा। पुरा विदेहनगरस्य शुद्धकेतुः नाम धर्माज्ञा राजा आसीत्। तस्य पुत्रः जीमूतवाहनः बाल्यकालात् एव धर्मनिष्ठः, त्यागशीलः, परोपकाररतः, दीनानुकम्पी च आसीत्। सः स्वेच्छया धर्माचरणं कर्तुं राज्यं त्यक्त्वा वनं गतवान्। एकदा सः सागरतीरे भ्रमन् एकं वृद्धं नागं विलोकयति। सः अत्यन्तं दुःखितः आसीत्। जीमूतवाहनः तं पृष्टवान्, किं कारणं भवतः दुःखस्य? नागः: हे राजपुत्र, अस्माकं नागकुलं गरुणेन खाद्यते। प्रतिदिनम् एकः नागः तस्मै दातव्यः भवति। अद्य मम पुत्रस्य शङ्खचूडस्य क्रमः अस्ति। अहं कुलविहीनः भविष्यामि इति कारणेन दुःखितोऽस्मि। कोष्ठके तं दुःखितं दृष्ट्वा जीमूतवाहनः अत्यन्तं द्रवितचित्तः जातः। पश्चात् विचिन्त्य जीमूतवाहनः उक्तवान्, यदि मम शरीरं गरुडस्य क्षुधार्थं पर्याप्तं स्यात् तर्हि अहं तस्य स्थाने स्वदेहं दास्यामि। जीमूतवाहनः तं नागं रक्षितुं स्वयं शङ्खचूडनागस्य रूपं धृत्वा गरुडस्य समीपं गतः। गरुडः तं नागं कोष्ठके जीमूतवाहनं गृहीत्वा शिलाखण्डे क्षिप्त्वा भोक्तुम् आरब्धवान्। गरुडस्य भोजनकाले जीमूतवाहनः किमपि कष्टं न दर्शितवान्। अत्यन्तं सहिष्णुतया तत्र निश्चलः स्थितवान्। निर्विकारचित्तं तं दृष्ट्वा गरुडः अचिन्तयत्, एषः न कोऽपि सामान्यः नागः, यः स्वमृत्युसमये अपि ईदृशं धैर्यं धारयति। ततः स भोजनात् विरम्य तस्य वास्तविकं परिचयं ज्ञातुम् इष्टवान्। सर्वं वृत्तान्तं ज्ञात्वा
तस्य साहसं कारुण्यं परोपकारभावनां च दृष्ट्वा तं साधुवादेन सह मुक्तवान्। सः नागवंशस्य हननात् वरंसे इति प्रतिज्ञामपि कृतवान्। अत्र श्लोकं विहितमस्ति परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थम् इदं शरीरम्। परियोजनाकार्यम्। प्रथमं कर्तव्यनिष्ठाम् अधिकृत्य 10 सूक्तीनां श्लोकानां वा संग्रहणं कुरुत। द्वितीयम् अस्य पाठस्य कृते कानिचन नूतनानि शीर्षकाणि लिखत। इति 10मः पाठः। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः प्रसीदरञ्जनमेहरः। ध्वन्याङ्कनं प्रसूमकुमार। निर्माणसहयोगः सौम्यमलिक्। निर्देशनं तथा निर्माणं विमलेशचौधरी। एवं च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।